श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं षड्विंशत्यधिकशततमः सर्गः। बहूनि नाम वर्षाणि गतस्य सुमहद्वनं शृणोम्यहं प्रीतिकरं मम नाथस्य कीर्तनं। कल्याणी बत गा तेयं लौकिकी प्रतिभाति मां एति जीवन्तमानन्दो नरं वर्षशतादपि। राघवस्य हरीणां च कथमासीत् समागमः कस्मिन् देशे किमाश्रित्य तत्त्वमाख्याहि पृच्छतः। सपृष्टो राजपुत्रेण भृत्यां समुपवेशितः आचचक्षे ततः सर्वं रामस्य चरितं वने। यथा प्रव्राजितो रामो मातुर्दत्तौ वरौ तव यथा च पुत्रशोकेण राजा दशरथो मृतः। यथा दूतैस्त्वमानीतस्तूर्णं राजगृहात् प्रभो त्वया योध्यां प्रविष्टेन यथा राज्यं न चेत्सितम् क्षेप्सितं चित्रकूटगिरिं गत्वा राज्येनामित्र कर्षणः निमन्त्रन्नतस्त्वया भ्राता धर्ममाचरता सतां। स्थितेन राज्ञो वचने यथा राज्यं विसर्जितम् आर्यस्य पादुके गृह्य यथासि पुनरागतः। सर्वमेतन्महाबाहो यथावद्विदितं तव त्वयि प्रतिप्रयाते तु यद्वृत्तं तन्निबोध मे। अपयाते त्वयि तदा समुद्धान्तं मृगाद्विजं परिद्यूनमिवात्यर्थं तद्वनं समपद्यत। तद्दस्ति मृदितं घोरं सिंहव्याघ्रमृगाकुलं प्रविवेशात विजनं सदण्डकावणम् महदण्डकावणं। तेषां पुरस्ताद् बलवान् गच्छतां गहने वने विनदन् सुमहानादं विराद प्रत्यदृश्यत। तमुत्क्षिप्यमानादं ऊर्ध्वबाहुमदो अधोमुखं निकाते प्रक्षिपन्ति स्म नदन्तमिव कुञ्जरम्। तत्कृत्वा दुष्करं कर्म भ्रातरौ रामलक्ष्मणौ सायाह्ने शरभङ्गस्य रम्याश्रममीयतुः। शरभङ्गे दिवं प्राप्ते रामसत्यपराक्रमः अभिवाद्य मुनीन् सर्वान् जनस्थानमुपागमत्। चतुर्दशसहस्राणि जनस्थाननिवासिनात् निवासिनां हता निवसता तत्र राघवेन महात्मना। एकेन सह संगम्य रामेण रणमूर्धनि आह्वश्चतुर्थभागेन निःशेष राक्षसाः कृताः। महाबला महावीर्यास्तपसो विघ्नकारिणः निहता राघवेनाजौ दण्डकारण्यवासिनः। राक्षसाश्च विनिष्पिष्टाः करश्च निहतोरणे। दूषणं चाग्रतो हत्वा त्रिशिरस्तदनन्तरं पश्चात् चूर्पणखा नाम रामपार्श्वमुपागता। ततो रामेण सन्दिष्टो लक्ष्मण सहसोत्थितः प्रगृह्य खड्गं चिच्छेद कर्णनासे महाबलः। ततस्तेनार्दिता बाला रावणं समुपागता। रावणानुचरो घोरो मारीचो नाम राक्षसः। लोभयामास वै देहीं भूत्वा रत्नमयो मृगः। सा ताम् अब्रवीदृष्ट्वा वैदेही गृह्यतामिति। अयं मनोहरकान्त आश्रमो नो भविष्यति। ततो रामो धनुष्पाणिर्मृगं तदनुगधावति। सतं जगान धावन्तं शरेणानत पर्वणाम् अत सौम्यं दशग्रीवो मृगयां याति राघवे। लक्ष्मणे चापि निष्क्रान्ते प्रविवेशाश्रमं तदा
जग्रह तरसा सीताम सहस के रोहिणीमिव त्रातु कामं ततो युद्धे हत्वा गृध्रं जटायुषं प्रगृह्य सहसा सीतां जगामाशु स राक्षसः ततस्वद्बुध सङ्काशाः स्थिता पूर्वत मूर्धनि सीतां गृहीत्वा गच्छन्तं वानराः पूर्वतोपमाः तदृशुर् विस्मिताकारा रावणं राक्षसाधिपं ततः शीघ्रतरं गत्वा तद्विमानं मनोजवम् आरुह्य सह वैदेह्या पुष्पकं स महाबलः प्रविवेश तदालङ्कां रावणो राक्षसेश्वरः तां सुवर्णपरिष्कारे शुभे महतिवेश्मनि प्रवेश मैथिलीं वाक्यैः सान्त्वयामास रावणः तृणवद्भाषितं तस्य तं च नैरृतपुङ्गवम् अचिन्तयन्ती वैदेही ह्यशोकवनिकां गता न्यवर्तत तदा रामो मृगं हत्वा तदा वने निवर्तमान काकुत्स्थो दृष्ट्वा गृध्रं च विव्यते गृध्रं हतं तदा दृष्ट्वा रामः प्रियतरं पितुः मार्गमाणस्तु वैदेहीं राघवसह लक्ष्मणः गोदावरी मनुचरन् वनोद्येषांश्च पुष्पितान् आसेदतु अतुर्महारण्ये कबन्दं नाम राक्षसं ततः कबन्दवचनात् रामः सत्यपराक्रम ऋष्यमूकगिरिं गत्वा सुग्रीवेण समागतः ततः समागमः पूर्वं प्रीत्या हार्दो व्यजायत भ्राता निरस्तक्रुद्धेन सुग्रीवो वालिनापुरा इतरेतर संवादात् प्रणयस्तयोः रामस्वाबाहुवीर्येण स्वराज्ये प्रत्यपादयत् वालिनं समरे हत्वा महाकायं महाबलं सुग्रीवस्थापितो राज्ये सहित सर्ववानरैः रामाय प्रतिजानीते राजपुत्र्यास्तु मार्गणम् आदिष्टा वानरेन्द्रेण सुग्रीवेण महात्मना दशकोट्यप्लवङ्गानां सर्वा प्रस्थापिता दिशः तेषां नो विप्रनष्टानां विन्द्ये पर्वतसत्तमे वृषं शोकपितप्तानां महान् कालोऽत्यपवर्तत भ्राता तु गृध्रराजस्य सम्पातिर्नाम वीर्यवान् समाख्याति स्म वसतीं सीतां रावणमन्दिरे सोऽहं दुःखपरीतानां दुःखं त्यज्ञातीनां नुदन् आत्मवीर्यं समास्ताय योजनानां शतं प्लुतः तत्राहमेका कामद्राक्षम् अशोकवनिकां गतां कौशेयवस्त्रं मलिनां निरानन्दां दृढव्रतां तया समेत्य विधिवत् पृष्ट्वा सर्वमनिन्दिताम् अभिज्ञानं मया दत्तं रामनामाङ्गुलीयकम् अभिज्ञानं मणिं लब्ध्वा चरितार्थोऽहमागतः मया च पुनरागम्य रामस्याक्लिष्टकर्मणः अभिज्ञानं मया दत्तम् अर्चिष्मांस्य महामणिः श्रुत्वा तां मैथिलीं रामस् त्वाशंसे च जीवितम् जीवितान्तमनुप्राप्तः प्रीत्वा मृतमिवातुरः उद्योजयिष्यन्नुद्योगं तग्रे दद्रे लङ्कावदे मनः जिगांसुरिव लोकान्ते सर्वान् लोकान् विवावसुः ततः समुद्रमासाद्य नलं सेतुमकारयत् अतरत् कपिवीराणां वाहिनी तेन सेतुना प्रहस्तमवि अवदीर्नीलः कुम्भकर्णं तु राघवः लक्ष्मणो रावणसुतं स्वयं रामस्तु रावणम्
सशक्रेण समागम्य यमेन वरुणेन च महेश्वर स्वयं भूम्यां तथा दशरथेन च तैश्च दत्तवर श्रीमान् ऋषिभिश्च समागतैः सुरर्षिभिश्च काकुत्स्थो वरालेभे परन्तप स तु दत्तवरप्रीत्या वानरैश्च समागतः पुष्पकेन विमानेन किष्किन्धामभ्य अभ्युपागमत् गङ्गा पुनरासाद्य वसन्तं मुनिसन्निधौ अविघ्नं पुष्प योगेन श्वो रामं द्रष्टुमर्हसि ततः स वाक्यैर्मधुरैः हनुमतो निशम्य हृष्टो भरत कृताञ्जलिः उवाच वाणीं मनसप्रहर्षिणीं चिरस्य पूर्णः खलु मे मनोरथः इत्याश्रये श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे षड्विंशत्यधिकशततमः सर्गः।